इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। विकसित भारत जी रामजी इत्यादीनि अनेकानि ऐतिहासिक विधेयकानि स्वीकृत्य संसदः शीतकालिकसत्रस्य समापनम् अभवत्। राष्ट्रपतिः द्रौपदी मुर्मू इत्येषा प्राशासनिक सेवानियुक्तिषु सत्यनिष्ठायाः प्रामाणिकतायाः च उपरि अवधानं दातव्यमिति अवोचत्। नागरिक विमानन मन्त्रालयः उत्तरभारते कुहुकाच्छादनदृष्ट्या अद्यतनानि विवरणानि द्रष्टुं यात्रिकान् अभ्यर्थयत्। अपि च पुरुष क्रिकेट क्रीडायाम् अद्य सायंकाले अहमदाबाद नगरे भारत दक्षिण अफ्रीका देशयोः मध्ये पञ्चमा अन्तिमा च T20 इति अन्ताराष्ट्रिय क्रीडा भविष्यति। अथ वार्ताः विस्तरेण। संसदः उभयसदनयोः 19 दिवसानां शीतकालीन सत्रस्य अनिर्दिष्टकालाय स्थगनम् अजायत्। लोकसभायाः अध्यक्षः ओम बिरला वर्यः स्वस्य समापनोद्बोधने अवदत् यत् सभायाः उत्पादकता प्रायः 11% आसीत्। सः अवदत् यत् सभायाः आहत्य 15 उपवेशनानि अभवन्। सभायाः सुगमतया सञ्चालने सहकाराय च सः सर्वेभ्यः सदस्येभ्यः धन्यवादान् अयच्छत्। माननीय सदस्यगण, अब हम 18वीं लोकसभा के छठे सत्र की समाप्ति की ओर आ गए हैं। इस सत्र में हमने 15 बैठकें की। आप सभी के सहयोग से इस सत्र में सभा की उत्पादकता 111% रही। सभा की कार्रवाई अनिश्चित काल के लिए स्थगित की जाती है। राज्यसभायाः सभापतिः सीपी राधाकृष्णन् वर्यः स्वस्य समापनोद्बोधने अवदत् यत् सभायां प्रायः 92 होराः कार्यम् अजायत्। सहैव हि 21% च उत्पादकत्वम् अभवदिति। सः अवदत् यत् सत्रे 69 स्वायत्तसदस्यानां विधेयकाः प्रस्तुताः सन्ति। सः अवदत् यत् ऐतिहासिक लोकतान्त्रिक महत्वस्य विषयेषु उच्चगुणवत्तायुतैः वादविवादैः सह चर्चया च सत्रमिदं चिह्नितम् आसीत्। सः अवदत् यत् राष्ट्रियगीतस्य वन्दे मातरम् इत्यस्य 150तमे वार्षिकोत्सवावसरे सभायां विशेष चर्चा अभवत्, यस्मिन् 82 सदस्याः भागम् अगृह्णन्। सः अवदत् यत् सभायां निर्वाचनपरिष्कारेति विषये अपि चर्चा अभवत्, यस्मिन् 57 सदस्याः देशस्य लोकतान्त्रिक प्रक्रियायाः सुदृढीकरणविषये स्वविचारान् पटलं पुरतः स्थापितवन्तः। राज्यसभाप्रमुखः ह्यस्तनीयं कोलाहलमपि समुल्लेखयन् चिन्तां प्रकटितवान्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या हैदराबादे राज्य लोकसेवा आयोगस्य अध्यक्षाणां 2 दिवसीय राष्ट्रिय सम्मेलनम् उद्घाटितवती। अवसरेऽस्मिन् राष्ट्रपतिः भारतीय प्राशासनिक सेवाधिकारिणां प्रवेश प्रक्रियायां सत्यनिष्ठा निष्पक्षताश्च सर्वोच्च प्राथमिकतास्तरे सन्धारयितुं स्ववक्तव्यं प्रतिपादितवती। राष्ट्रपतिना प्रोक्तं यत् राजनीतिक आर्थिक शक्त्या देशम् अग्रे नेतुं लोकसेवकानां भूमिका महती आवश्यकी वर्तते। संघ लोकसेवा आयोगस्य अध्यक्षेण अजय कुमारेण प्रोक्तं यत् विधिनियमानुसारेण प्रवेश प्रणालिकां सुदृढं कर्तुं नालसर विश्वविद्यालय हैदराबाद राज्य लोकसेवा आयोगानां च सक्रिया भूमिका महत्वपूर्णा वर्तते इति। केन्द्रीय पर्यावरण वन ऋतु परिवर्तन मन्त्रिणा भूपेन्द्र यादवेन प्राधिकरणं निर्दिष्टं यत् दिल्ली राष्ट्रिय राजधानी क्षेत्रे सप्ताहाभ्यन्तरे वायोः गुणवत्तां भद्रतम कर्तुं प्रयासाः कुर्युरिति। तेन प्रतिपादितं यत् नवदिल्ल्यां वायुप्रदूषण सम्बद्ध उच्चस्तरीयं समीक्षोपवेशनं सञ्जातमिति। मन्त्रिणा प्रोक्तं यत् सन्दर्भेऽस्मिन् समीक्षित प्रस्तावः दिल्ली हरियाणा उत्तरप्रदेशीय नगरनिगमेभ्यः प्रेषितः।
तेन उद्घोषितं यत् जनवरी मासे सन्दर्भेऽस्मिन् दृढोपायाः विधास्यन्ते। तेन प्राधिकरणं निर्दिष्टं यत् मार्गीय धूलिं विनिर्माणकार्याणि च अवरुद्धानि भवेयुरिति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। नागर विमान सचिवेन समीर सिन्हा वर्येण प्रोक्तं यत् विगतैकदशके आन्तरिक विमान यातायाते 9% वार्षिक वृद्धिः आकलिता। नवदिल्ल्याम् अद्य सुरक्षा सम्मेलनं सम्बोधयन् असौ उक्तवान् यत् एयर कार्गो इत्यस्मिन् 2.9% वृद्धिः संजातास्ति। तेन भणितं यत् भारतीय नागर विमानन कार्गो इत्यस्य संख्यायां 14/2000 95,300 विवर्ध्य अधुना पादोन 800 वृद्धिः सुनिश्चितास्ति। नागरिक विमानन मन्त्रालयः प्रतिपादितवान् यत् उत्तरभारतस्य क्षेत्रेषु कुज्झघटिकायाः कारणात् वैमानिक सेवाः प्रभाविताः सन्ति। मन्त्रालयेन यात्रिणः अभ्यर्थिताः यत् ते वैमानिक सूचना सम्पर्क यात्रायाः अतिरिक्त समय प्रदान सम्बद्ध सर्वासां सेवानां विषये जागरूकाः भवेयुरिति। यात्रिणां सहायतार्थं विमानपत्तनेपि यात्री सुविधादलं नियुक्तमस्ति। प्रधानमन्त्री नरेन्द्र मोदी श्वः पश्चिमबंगप्रदेशस्य भ्रमणे भविष्यति। भ्रमणकाले प्रधानमन्त्री नदिया जनपदस्य राणाघाट इत्यत्र राष्ट्रिय राजमार्ग परियोजनानां शिलान्यासम् उद्घाटनं च करिष्यति। सः तत्र जनसमूहमपि सम्बोधयिष्यति। प्रधानमन्त्री मोदी प्रायः 32 कोटि रूप्यकाणां द्वयोः राष्ट्रिय राजमार्गयोः परियोजनानाम् उद्घाटनं शिलान्यासं च करिष्यति। एते प्रकल्पाः कोलकाता सिलिगुड़ी नगरयोर्मध्ये महत्वपूर्ण सम्पर्कमार्गरूपेण कार्यं करिष्यन्ति। एते मार्गाः यात्राकालं प्रायः घण्टाद्वयं यावत् न्यूनीकरिष्यन्ति, येन वाहनानां द्रुतं सुगमञ्च सञ्चारः सुनिश्चितः भविष्यति। प्रधानमन्त्री श्वस्तनादेव आरभ्य असम राज्यस्यापि 2 दिवसीय यात्राम् आरप्स्यते। भ्रमणकाले प्रधानमन्त्री लोकप्रिय गोपीनाथ बारदोलोई अन्ताराष्ट्रिय विमानस्थानकस्य नूतन टर्मिनलाख्यस्य भवनस्य उद्घाटनं करिष्यति। भ्रमणस्य अन्तिमे दिने श्रीमोदी गुवाहाटी इत्यत्र बोरगांव नगरस्य शहीद स्मारकक्षेत्रे ऐतिहासिकस्य असम आन्दोलनस्य हुतात्मान् प्रति श्रद्धाञ्जलिम् अर्पयिष्यति। पश्चात् प्रधानमन्त्री असम वैली फर्टिलाइजर एंड केमिकल कंपनी लिमिटेड इत्यस्य अमोनिया यूरिया इति परियोजनायाः भूमिपूजनमपि करिष्यति। पूर्वोत्तरक्षेत्रस्य विकासमन्त्री ज्योतिरादित्य सिन्धिया वर्यः अद्य पूर्वोत्तरक्षेत्रे हस्ततन्तूनां हस्तशिल्पस्य च सुदृढीकरणार्थम् उच्चस्तरीय कार्यबलसभायाम् आभासीय माध्यमेन भागम् अगृह्णात्। सामाजिक प्रसार माध्यमे श्री सिन्धिया वर्यः अवदत् यत् सभैषा कौशल उन्नयन गुणवत्ता प्रमाणीकरणेन सह अस्मिन् प्रदेशे सुस्थिर तन्तुवर्ण इत्यादीनां प्रमुख क्षेत्राणां विषये केन्द्रितम् आसीदिति। लोक परिदेवना मन्त्रालयः DARPG इति प्रवर्तमान वर्षस्य दिसम्बर मासे प्रशासन गांव की ओर इति विषयं पुरस्सरं सुशासन सप्ताहः आमानयति। सप्ताहस्य आयोजनम् अद्य प्रभृति प्रारब्धम्। अस्योद्देश्यं नवदिल्ल्यां राष्ट्रव्यापी दिङ्निर्देशानां प्रसारणमस्ति। DARPG इत्यस्य सचिवा रचना सिन्हावर्या भणितवती यत् सुशासनं मूलरूपेण भद्रतम सेवा प्रदानस्य भावं प्रदर्शयति। प्रियाः श्रोतारः, अन्ते क्रीडावार्तासु क्रिकेट क्रीडावार्ता। पुरुष क्रिकेट क्रीडायां भारत दक्षिण अफ्रीका देशयोः मध्ये पञ्चमा अन्तिमा च T20 अन्ताराष्ट्रिय क्रीडा अद्य अहमदाबाद नगरस्य नरेन्द्र मोदी क्रीडाङ्गणे भविष्यति। क्रीडा सायं 7 आरप्स्यते। सूर्यकुमार यादव इत्यस्य नेतृत्वे भारतं सम्प्रति एकाङ्कस्योत्तरे अङ्कद्वयेन अग्रे अस्ति। बुधवासरे लखनऊ नगरस्य एकाना क्रीडाङ्गणे आयोजिता चतुर्थी क्रीडा कुहुकाधिक्येन निरस्ता आसीत् इति वार्ताः।